ഭഗവത്തെ വാസുദേവാ ശ്രീമന്നാരായണീയം ദശകം ഒന്ന് ഭഗവാന്റെ സ്വരൂപവും മാഹാത്മ്യവും സാന്ദ്രാനന്വബോധാത്മകമനുപമിതം കാൽദേശാവതിഭ്യം നിർമുക്തം നിത്യമുക്തം निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धेयदन्यत् तन्वा वाचा धिया वा भजति पदजन क्षुद्रतैव स्फुटेयं एते तावद् वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः सत्वं यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते बपुरिति बहुशश्रूयते व्यासवाक्यं तत् स्वच्छत्वाद्यतच्छादितपरसुखचित् गर्भनिर्भासरूपं तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहेते निष्कम्पे नित्यपूर्णे निरवधिपरमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मलब्रह्मसिन्धौ कल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मात् नो निष्कळस्त्वं सकल इति वचस्त्वत् कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे भजसे यत्क्रियामीक्षणाख्यां तेनैवो देति लीना प्रकृतिरसति कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमविभवाकुण्ठ वैकुण्ठरूपं तत्ते प्रत्यग्रधाराधरललितकलायावलि केलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारं लक्ष्मीनिशङ्गलीलानिलयनमृत स्यन्दसन्दोहमन्दहा सिञ्जत्सञ्जिन्तकानां बपुरनुकलये मारुदागारनाथा कष्टा ते सृष्टिचेष्टा बहुतरभवखेदावहा जीवभाचा इत्येवं पूर्वमालोचितमचितमया नैव मद्याभिजाने नो जीवा कथं वा मधुरतरमिदं त्वपुश्चिद्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुथाम्बोधिपूरे रमेरन् नम्राणां सन्निधत्से सततमपि पुरस्तैरनभ्यर्थितान् अभ्यर्थान् कामानजस्रं वितरसि परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवतिकफल पारिजातो हरे त्वं क्षुद्रं तं शक्रवाणी द्रुममभिलषति व्यर्थमर्थिव्रजोऽयं कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फतभाग्या त्वं चात्मा राम एवेत्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्कराधीश्वरविनियमनं विश्वतेजोहराणां तेजः संहारि विमलमपि यशो निस्पृहैश्चोपगीतं हङ्गा सङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तद्वादाकारवासिन्मुरहर भगवच्छब्दमुख्याश्रयोऽसि सर्वत्र गोविन्दनामसङ्कीर्तनं ॐ गो गो श्री 그룹표 남아함, 하리히옴, 옴 탓사대.